गणेश पुराणम् उपासनाखण्ड द्वितीयोऽध्यायः। सोमकान्तस्य अंगेभ्यः गलितकुष्ठरोगस्य उद्भवः, वनं गन्तुं च विचारः। सोतवाच, श्रूयतां ऋषयः सर्वे सोमकान्तस्य दुष्कृतम्। अकस्मात् अभवेत् तस्य गलत्कुष्ठोऽति दुःखदः। धर्मशीलस्य राज्ञोऽथ पूर्वकर्म विपाकतः। शुभं वाप्य शुभं कर्म न मुञ्चति नरं क्वचित्। यस्याम् कृतं भवति कर्म यत्, तस्याम् भुज्यते प्राणिभिर्ध्रुवम्। दुःखसागरमग्नोऽभूत् अप्लवो जलधौ यथा। वेदना मलभद्बह्वीं भुजङ्गेनेव दंशितः। नानाक्षत समाकीर्णः स्रवद् रक्तस्ततस्ततः। पूयशोणितवान् राजा कृमिभिर्विह्वलीकृतः। अस्तिशेषो भवद् राजा यक्ष्मणे वसमावृतः। चिन्तया व्याकुलीभूत सर्वेन्द्रियरुजान्वितः। ततो मात्यान् जगौ राजा मनसंहृद्य यत्नतः। राजोवाच, धिङ्मे राज्यं च रूपं च दिग्बलं जीवितं धनं। केनेदं कर्मबीजेन व्यसनं समुपस्थितं। कान्त्या सोमोजितो येन सोमकान्तस्तथो भवम्। येन मे साधवो दीनाः सन्तः सन्न्यासिनोऽपि च। पालितपुत्रवज्जान पदालोकास्तथा परे। येन मे निर्जितबाणैः शत्रवो घोररूपिणः। येन मे सकला पृथ्वी कृता स्ववशवर्तिनी। सम्यक् आराधितो देवः परमात्मा सदाशिवः। दुष्टसङ्गतिहीनेन चित्तनिग्रहकारिणा। येन मे वपुषा पूर्वम् इष्टगन्धानि सेविताः। तदिदानीं पूतिगन्धं अतो मे जीवितं वृथा। अतोऽहं काननं यास्ये सर्वेषामभ्यनुज्ञया। हेमकण्ठसुतं सर्वे बुद्धिविक्रमसंयुतं। सिञ्चन्तु राज्यहेतोर्मे पालयन्तु पराक्रमैः। इदानीं न प्रदर्शिष्ये मुखं लोके कथञ्चन। न मे राज्यैर्न दारैर्वा जीवितेन श्रियापि वा। प्रयोजनं महामात्याः करिष्ये स्वहितं वने। सूतोवाच, इत्युक्त्वा निपपातोर्व्यां तरुर्वातः तो यथा। पूयशोणितधर्मौघैर्व्याप्तोऽसौ द्विजसत्तमाः। कोलाहलो महानासीत् अमात्यानां च योषिता। आहाकारश्च लोकानां क्षणमासीत् सुदारुणः। वस्त्रप्रोञ्छनवाताद्यैर् औषधे क्षिप्रकारिभिः। मन्त्रिमन्त्र प्रयोगैस्तं सचेतनमकारयन्। स्वस्ते जाते नृपे तस्मिन् न मात्या प्राब्रुवन्निदम्। अमात्यावोचुः, तव प्रसादात् अमरेन्द्रतुल्यं भुक्तं सुखं सर्वजनेष्वसिद्धं।
कथं त्विदानीं त्वद्रुते वसामः कथं जीवेम पशुघ्नतुल्याः कतो तु राज्यं तव सूनुरेकः प्रभूतकोशो बलवान् रिपुघ्नः विहाय सर्वं सुखमद्य राजन् सहैव यामस्तु वनाय गन्तुं सूतोवाच ततः सुधर्मा वचनं जगाद वने नृपं सेवितोमेकवीरा व्रजे सहानेन प्रधानवर्या प्रशिष्टराज्यं सह मे सुतेन दुःखस्य भोक्तान् अपरोऽस्ति नैव सुखस्य वा पूर्वकृतस्य जन्तोः यथा यथा कर्म फलं प्रसक्तं तदेव भोग्यं स्वयमेव तद्रुक् मयापि नानाविधभोगवत्या सुखेन राज्यं परिभुक्तमस्य स्त्रीणां हि भर्त्रागमनं सहैव परत्र लोके मुनिभिः प्रदिष्टम् ततः पुत्रो हेमकण्ठो विनीतशोकसङ्कुलः उवाच तस्मिन् समये सोमकान्दमिदं वचः हेमकण्ठ उवाच ननो राज्येन दारैश्च प्राणैर्धनचयैरपि त्वां विना नृप शार्दूल कृत्यं नैवास्ति यत्क्वचित् विना स्नेहं यथा दीपो विना प्राणं यथा तनुः वृथा राज्यं तथा राजं स्त्वां विना धर्मपालक सूतोवाच अमात्यानां सुधर्मायाः पुत्रस्य वचनामृतं श्रुत्वा हृष्टमना राजा पुत्रं प्रोवाच धर्मतः राजोवाच पितुर्वाक्ये रतो नित्यं श्रद्धया श्राद्धकृत्तथा पिण्डदो यो गया यान्तो स पुत्र उच्यते धर्मशास्त्रार्थतत्त्वज्ञो नीतिज्ञोऽखिलदोषकृत् पितॄन् उद्धरते यस्तो पुत्रवान् पुत्र उच्यते अतो नीत्या समायुक्तः कुरु राज्यं ममाज्ञया अमात्ययुक्तशाधित्वं पुत्रबद्धा किल प्रजाः अहं वनं गमिष्यामि गलत्कुष्ठोऽतिगर्हितः प्रत्नया सुधर्मया सार्धम् अनुजानीहि सुव्रत प्रत्नया सुधर्मया सार्धम् अनुजानीहि सुव्रत इति श्रीगणेशपुराणे उपासनाखण्डे 2य अध्यायः।